ईश्वराय नमः। गौरवमञ्चाय भवद्भ्यः सर्वेभ्यः च नमः। एतेषु संस्कृतवाक्पङ्क्तौ मम शीर्षकः यमस्वरूपम्। तर्हि तु सर्वप्रथमं जैन योगदर्शनं प्रश्नः करोति पृच्छति प्रश्नं करोति कि यत् विवेकख्यातेः उत्पत्तेः किं कारणं, तर्हि उत्तरं प्राप्यते यत् नियमादीनां योगस्य अष्टाङ्गानां कर्तव्यं करोति तत् तदा चित्तगतदोषाणाम् अर्थात् अविद्यास्मिता रागद्वेषाभिनिवेशानाम् अभावः भवति, तावत् ज्ञानस्य प्रकाशः भवति इति विधि चित्त विवेक विवेक ज्ञान ज्योतिः। तर्हि तु सर्वप्रथमं सामान्यं यमः स्वरूपं किं? तो योगदर्शन पातंजलि योगदर्शन सूत्रमस्ति यत् अहिंसा सत्य स्थेय ब्रह्मचर्य अपरिग्रह यमः, अर्थात अहिंसा सत्यम अस्तेय ब्रह्मचर्यम अपरिग्रहश्च इति यमाः सन्ति। तर्हि सर्वप्रथमम् अहिंसा। का अहिंसा? हिंसा न अहिंसा। हिंसा का प्रयोजन योग प्रयोजन रहित। यदा जीवानां वधः हिंसा, जीवानां वधः नहीं मतलब न करना मतलब न कर्तव्यम् इति अहिंसा। इति अहिंसा यमेषु मूलमस्ति। द्वितीयं तु सत्यम। सत्यम मतलब अर्थात सत्यम वस्तु स्वरूपम यह भवति वस्तु स्वरूपम यथा वस्तु स्वरूपम दर्शनं भवति तदा तथा वदनं करोति इति सत्यम। तर्हि अद्यस्मिन् ज्ञातव्यमस्ति कि यत् सत्यं तदा वयं वदामः यदा